चतुर्थस्कन्धः अथ अष्टमोऽध्यायः। मैत्रेय उवाच सनकाद्या नारदश्च त्रिगुर्हंसोरुणिर्यतिः नैते गृहान् ब्रह्मसुता यावसन् ऊर्ध्वरेतसः धर्मस्य भार्यासीत् दम्भं मायां च शत्रुहन् सूतमिथुनत्तु जगृहे प्रजः तयो समभवल्लोभः विकृतिश्च महामते ताभ्यां क्रोधश्च हिंसा च यद्दुरुक्तिस्व सा कलिः दुरुक्तो कलिराधत्त भयं मृत्युं च सत्तम तयोश्च मिथुनं जज्ञे यातनानिरयस्तथा संग्रहेण मया ख्यातः प्रतिर्गस्तवानघ त्रिस्तुत्वैत पुमान् पुण्यम् विद्योति आत्मनो मलम् अथाद कीर्तये वंशम् पुण्यकीर्ते कुरुः स्वायम्भुवस्यापि मनो हरेरंशांश जन्मः
पते सुतौ वासुदेवस्य कलया रक्षायां जगदस्थितौ जाये उत्तानपादस्य सुनीति सुरुचिस्तयोः सुरुचिः प्रेयसी पत्युः नेतरायत्सुतो ध्रुवः एकदा सुरुचेः पुत्रम् अन्तमारोप्य लालयन् उत्तमं नारुरुक्षन्तम् राजा तथा चिकीर्षमाणं तम् सपत्न्यास्तनयं ध्रुवम् रुचिः शृण्वोरायः शेष्यमाह माहाति गर्वितः